शिवाय गुरवे नमः। अस्माकं तत्र संस्कृत सप्ताह प्रचलति। तत्र अद्य तृतीय चतुर्थ दिवसो वा कदिवस अस्ति भो आचार्य? पञ्चमदिवसः। अरे वाह, पंचम नामग्रहणमपि शोभनं तर्हि। अच्छा, तर्हि आद्य प्रतियोगिता अस्ति योगसूत्राणां 20 सूत्राणाम् उच्चारणं करणीयम् अस्माभिः। तत्र अस्माकं सद्धर्म संरक्षण विचक्षण वरेण्याः गुरुवर्याः भवतामत्र अस्यां प्रतियोगितां स्वागतं कुर्मः। पञ्चोली महाभागानां करतलध्वनितवलादेशां स्वागतम्। एते गुरुवर्याः अत्रत्य एव दर्शनसङ्काय अध्यक्षचरः आसन् पूर्वं। बहु वर्षपर्यन्तम् अत्र एव पाठितम्। अपरञ्च यशस्विनः तपस्विनः सन्ति, तत्र शरीरेण एव अवलोक्यते अस्माभिः। अनन्तरम् अस्माकं प्रोक्टर महोदय अध्यक्ष संस्कृत सप्ताहस्य अध्यक्षः अपि नागेन्द्रझा महोदयः सन्ति। तर्हि भवतामपि वयमत्र अस्यां प्रतियोगितायां करतलध्वनिद्वारा स्वागतं तथैव अस्माकं सांख्ययोग विभाग अध्यक्ष महोदय महेन्द्र सिलोडी महोदय तथा दर्शन संकाय प्रमुख अपि सन्ति, तथा योग विज्ञान केन्द्रस्य डैरेक्टर् पदे अपि सन्ति। अतः प्रातःकालात् आरभ्य सायङ्कालपर्यन्तं कार्यं क्रियते अत्र विद्यापीठे। अतः भवतामपि महेश महोदय तत्र संयोजकः दुर्लभः भवति। तर्हि अस्य कार्यक्रमस्य संयोजकः महन्त झा। अहं तु शुद्धानन्दः, तु महानन्दः, साधारण आनन्दः नास्ति, कीदृश आनन्दः, महानन्दः। अत्र भवतामेव स्वागतं कुर्मः। तथा च योगः कर्मसु कौशलं, तथैव अस्माकं जवाहरलाल् महोदयः तावत् यत् किञ्चित् कार्यं कुर्वन्ति सर्वं कुशलतापूर्वकं कुर्वन्ति। अतः भवतामपि स्वागतम्। सर्वेषां स्वागतं। यदि छात्राणां स्वागतं न स्यात् तर्हि किं भविष्यति? तर्हि भवतामपि स्वागतं कुर्मः अत्र अस्यां प्रतियोगितायां। अधुना कार्यक्रमः तावत् आह्वानं प्रति महानन्दझा महोदयः। अस्माकं गुरूणां पाठक महोदयानां समितिपक्षतः वयं स्वागतं कुर्मः। अधुना प्रतियोगिता प्रारभ्यते। प्रतियोगितायाः नियमः भविष्यति, यः छात्रः प्रथमसूत्रादारभ्य 20 सूत्रपर्यन्तं पाठं श्रावयति चेत् वरं यः कश्चित् मध्ये विस्मरति सः तत्रैव प्रतियोगितां परित्यज्य स्वस्थानं गच्छति। एषः नियमः सर्वैरपि पालनीयः। अधुना प्रथमक्रमाङ्के अस्ति शिवमूर्ति त्रिपाठी। सः अत्र आगत्य सूत्राणि शिवमूर्ति त्रिपाठी। शिवमूर्ति त्रिपाठी कक्षा का से पादाञ्जलयोगसूत्रं समाधिपादः अथ योगानुशासनं योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुस्वरूपेव स्थानं वृत्तिसारूप्यमितरत्र वृत्तयः पञ्चतयः क्लिष्टा क्लिष्टाः प्रमाणविपर्यविकल्पनिद्रास्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठं सप्तज्ञानानुपाती वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बनावृत्तिर्निद्रा अनुभूतविषया सम्ब्रह्मसस्मृति अभ्यासवैराग्याभ्यां तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः
चतुर्दीर्घकाल नैरन्तर्य सत्कार सेवितो दृढभूमि दृष्टानुश्रविक विषय वितृष्णस्य वशीकार संज्ञा वैराग्यम तत्परम पुरुष ख्यातेर्गुण वैतृष्ण्यम वितर्क विचारानंदस्मिता रूपानुगमात् संप्रज्ञातः विराम प्रत्ययाभ्यास पूर्वः संस्कार से शून्यः भव प्रत्ययो विदेहे प्रकृतिलानयम् श्रद्धा वीर्य स्मृति समाधि प्रज्ञा पूर्वक इतरेषाम् विलियम मंगलाचार्य रवि कुमार शर्मा। मंचोपस्थितेभ्यो सर्वेभ्यो नमो नमः। अत्र किञ्चित् शङ्का वर्तते। सप्तदशतमे सूत्रे पाठभेदः दृष्टः। तत्र कुत्रचित् रूप इति शब्दः उल्लिखितः अस्ति, अत्र रूप इति शब्दः नास्ति। ॐ योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। ॐ पातञ्जलयोगदर्शनं समाधिपादः अथ योगानुशासनं योगश्चित्तवृत्तिनिरोधः तदा दृष्टस्वरूपेवस्थानं वृत्तिसारूप्यनितरत्र वृत्तयः पञ्चतयः क्लिष्टाः प्रमाणविपर्ययविकल्पनिद्रास्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठं शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बनावृत्तिर्निद्रा अनुभूतविषया सम्प्रमोषः स्मृतिः अभ्यासवैराग्याभ्यान्तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्यसत्कारासेवितो दृढभूमिः दृष्टानुश्रविकविषय वितृष्णस्य वशीकारसंज्ञा वैराग्यं तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यं वितर्कविचारानन्दास्मितानुगमात् सम्प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः भवप्रत्ययो विदेह प्रकृतिलयानां श्रद्धा वीर्य स्मृति समाधि प्रज्ञापूर्वक इतरेषां तीव्रसंवेगानामासन्नः। कृष्णकांत तिवारी। कृष्णकांत